हरि ओं ॐ नमो भगवते वासुदेवाय श्रीमद्भागवते दशमस्कन्धे अध तृतीयोऽध्यायः श्रीशुगौ वाचा अध सर्वगुणोपेदःकालः परमशोभनः यर्ह्ये वादनजन्मक्षं चान्दक्षग्रहतारकम् दिशप्रसे दुर्गगनं निर्मलोडुगणोदयं महीमङ्गलभूयिष्ठपुरग्रामव्रजाकरा नद्यः प्रसन्नसलिलाहृदा जलरुहश्रियः विजाळिकुलसंनादस्तभगावनराजयः भवौ वायुः सुखस्पर्शः पुण्यगन्धवः शुजिः अग्नयश्च द्विजातीनां शान्दास्तत्र समिन्ध मनां स्यासन् प्रसन्नानि साधूनामसुरद्रुहां जायमाने जने तस्मिन् ने दुर्दुन्दुभयो दिवि जगुःकिन्नरगन्धर्वास्तुष्टुः सिद्धचारणाः विद्याधर्यश्च नन्द्रदुरप्सरोभिः समं तदा मुमुचुर्मुनयो देवासुमनांसि मुदान्विताः मन्दं मन्दं जलधरा जगर्जुरनुसागरं निशीथे तममुद्भूते जायमाने जनार्दने देवख्यां देवरूपिण्यां विष्णुः आविरासीद्यथा प्राच्यां दिशीन्दुरिव पुष्कलः सर्वत्र गोविन्दनामसङ्गीर्तनं गोविन्द गोविन्द श्रीहरये नमः तमद्भुदं बालकमम्बुजे क्षणं चतुर्भुजं शङ्खगदार्युदायुधं श्रीवत्सलक्ष्मं गणशोभिकौस्तुभं पीताम्बरं सान्द्रपयोदसौभगं महार्हवैडूर्यकिरीडकुण्डलत्युषा परिष्वक्तसहस्रकुन्दलम् उद्धामकाञ्चं गतकङ्कणादिभिर्विरोचमानं वसुदेवाक्षता सर्वत्र गोविन्दनामसङ्गीर्तनं गोविन्द गोविन्द <laughs> सविस्मयोद्भुल्लविलोचनो हरिं सुतं विलोक्या नगदुन्धुभिस्तदा कृष्णावतारोत्सवसम्भ्रमो स्पृशन्मुदा द्विजेभ्यो युदमप्लुतो गवाम् अधैनमस्तौ दवधार्यपूरुषं परं नदाङ्गः कृदधीकृताञ्जलिः स्वरोचिशा सूतिकागृहं विरोचयन्तं गदभीः प्रभाववित वसुदेव उवाच विदितोऽसि भवान् साक्षात्पुरुषः प्रकृतेः परः केवलानुभवानन्दस्वरूपः सर्वबुद्धिदृक् स एव स्वप्रकृत्येदं सृष्ट्वाग्रे त्रिगुणात्मकं तदनुत्वं ह्यप्रविष्टः प्रविष्ट इव भाव्यसे यधेमीभिदृदा भावास्तथा ते बृदैः सह नानावीर्याः पृथग्भूता विराजं जनयन्दिः सन्निपत्य समुत्पाद्य दृश्यन्देऽनुगदा इव प्रागेव विद्यमानत्वान्न तेषामिह सम्भवः एवं भवान् बुद्ध्यनुमेयलक्षणैर्ग्राहैर्गुणैः सन्नपि तद्गुणाग्रहः अनावृतत्वाद्बहिरन्तरं न ते सर्वस्य सर्वात्मनात्मवस्तुनः य आत्मनो दृश्यगुणेषु सन्निधिव्यवस्यते स्वव्यतिरेकतो बुधः विनानुवादं न च तन्मनीषितम्

त्वत्तोऽस्य जन्मस्ति संयमान् विभो वदन्त्यनिहादगुणादविक्रियाद त्वयीश्वरे ब्रह्मणि नो विरुध्यते त्वदाश्रयत्वादुपचर्यते गुणैः सत्वं त्रिलोकस्ति दये स्वमायया शुक्लं खलु वर्णमात्मनः सर्गाय रक्तं रजसोपबृंहितं कृष्णं च वर्णं तमसा जनात्यये त्वमस्य लोकस्य विभोरिरक्षिषु गृहेवतीर्णोऽसि ममाखिलेश्वर राजन्यसंज्ञासुरकोडियुधवैर्निर्व्यूह्यमाना निहनिक्षसे निक्षसे च मूः अयं तसभ्यस्तव जन्मनौ गृहे श्रुत्वा अग्रजांस्तेऽनवधीत्सुरेश्वर सतेव तारं पुरुषैः समर्पितं श्रुत्वाधुनैवाभिसरत्युदायुधः श्रीशुगौवाच अधैनमत्मजं वीक्ष्य महापुरुषलक्षणं देवगीतमुबाधावत् कंसाद्भीता शु शुजिस्मिता देवक्युवाच रूपं यत्तत्प्राहुरव्यक्तमाद्यं ब्रह्मज्योतिर्निर्गुणं निर्विकारं सत्तामात्रं निर्विशेषं निरीहं सत्त्वं विष्णुरध्यात्मदीपः सर्वत्र गोविन्दनामसङ्कीर्तनम् गोविन्द गोविन्द नष्टे लोगे महाभूतेक्षादिभूतं कथेषु व्यक्ते व्यक्तं कालवेगेन याते भवानेग शिक्षते शेषसज्ञः योऽयं कालस्तस्य ते व्यक्तबन्धो चेष्टामाहुश्चेष्टधेयेन विश्वम् निमेषादिर्वत्सरान्दो महीयां स्तं त्वेषानं क्षेमधामप्रपद्ये मर्त्यो मृत्युव्यालभीदः पलायन् लोकान् सर्वान् निर्भयं नाध्य गच्छद त्वत्पादाब्जं प्राप्य यदृच्छयाद्य स्वस्थश्चेदे मृत्युरस्मादपैति सत्वं घोरादुग्रसेनात्मजान्नस्त्राहित्रस्तान् भृत्यवित्रासहासि रूपं चेदं पौरुषं ध्यानधिक्ष्ण्यं मा प्रत्यक्षं मां सदृशां कृषिष्ठाः जन्मते मय्यसौ पापो मा विद्यान्मधुसूदनसमुद्दिजे भवद्धेदोः कंसादहमधीरधीः उपसंहरविश्वात्मन्नदो रूपमलौकिकं शङ्घचक्रगदापद्मश्रिया जुष्टं च दुर्भुजं विश्वं यदेतत् स्वतनौ निशान्दे यथावकाशं पुरुषः परो भवान् मम गर्भगोभूत् अहो नृलोकस्य विडम्बनं हि तत् श्रीभगवानुवाच त्वमेव पूर्वसर्गे भूः पृश्निस्वायं भुवे सति तदायं सुतपानाम प्रजापतिरकल्मषः युवां वै ब्रह्मणादिष्टौ प्रजासर्गे यदा तदः सन्नियम्यद्रियग्रामं ते वाधे परमं तवः वर्षवादा हिमघर्मकालगुणाननु सहमानो श्वासरोधविनिर्धूतमनोमलौ शीर्णपर्णानिलाहारावुपशान्देन चेदसा मत्तः कामानभीत्सन्दो मदाराधनमीहधुः एवं वां दप्यतोस्तीव्रं तपः परमदुष्करं दिव्यवर्षसहस्राणि द्वादशेयुर्मदात्मनोः तदा वां परितुष्टोऽहममुना बभुषा नघे तव सा श्रद्धया नित्यं भक्त्या हृदि भावितः प्रादुरासंवरदराटयुवयोः कामदित्सया प्रियतां वर इत्युक्ते मादृशो वां मृदस्सुदः अजूष्टग्राम्यविषया वनपत्यो च दम्पती न वव्राधेववर्गं मे रोहि मोहितो मम मायया गदे मयि युवां लब्धा वरं मत्सदृशं सुतं ग्राम्यान् भोगानभुञ्जाधां युवां प्राप्तमनोरथौ अदिष्ट्वान्यतमं लोके शीलौदार्यगुणैः समम् अहं सुधो वामभवं तयोर्वां पुनरेवाहमदित्यामास कश्यपात् उपेन्द्र इति विख्यातो वामनत्वाच्च वामनः तृतीयेऽस्मिन् भवेहं वै तेनैव बभुषाधवां जातो भूयस्तयोरेव सत्यं मे व्याहृतं सति वेदद्वां दर्शितं रूपं प्राग्जन्मस्मरणाय मे नान्यधामद्भवं ज्ञानं मत्यलिङ्गेन जायते युवां मां पुत्रभावेन ब्रह्मभावेन च सकृत् चिन्तयन्तो कृतस्नेहौ यास्ये धे मद्गतिं पराम् श्रीशुगौवाच इत्युक्त्वासिद्धरिस्तूक्ष्णीं भगवानात्ममायया पित्रोः सम्पश्यदो सद्यो बभूव प्राकृतशिशुः ततश्च शौर्यर्भगवत्प्रज्योतितः सुतं समादाय स गृहात् यदा बहिर्गन्तुमियेष तर्ह्यजा या योगमायाजनिनन्दजायया सर्वत्र देवी नाम सङ्कीर्तनं जय जय महादेवी तया हृदप्रत्यय सर्ववृत्तिषु द्वास्थेषु पौरेक्षभिषायि द्वारस्तु सर्वाः पिहि दुरत्यया बृहत्कपाटाय सकीलशृङ्खलैः ताः कृष्णवाहे वसुदेव वा आगदे स्वयं व्यवर्यन्द यधा तमोरवेः ववर्षवर्जन्य उवांशुगर्जितः शेषोन्नगाद्वारि निवारयन् भणैः मघोनिवर्ष्यत्यसहृद्यमानु भयानगावर्ति सदा कुला नदी मार्गं ददो सिन्धुरिव श्रियः पदेः नन्दव्रजं शौर्यरुपेत्य तत्र तान् गोपान् प्रसुप्तानुपलभ्य निद्रया सुदम्यशोदाशयने निधाय पुनर्गृहानगाद देवक्या वसुदेवो वसुदेवोधारिकां प्रतिमुच्य पदोर्लोहमास्ते पूर्ववदावृतः यशोदानन्दपत्नी च जातं परममुद्यत न तल्लिङ्गं परिश्रान्ता निद्रयावगदस्मृतिः सर्वत्र गोविन्दनामसङ्कीर्तनम् गोविन्द गोविन्द गोविन्दगोविन्द श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे कृष्णजन्मनि तृतीयोऽध्यायः सर्वत्र गोविन्द गोविन्द श्रीहरये नमः